त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव नमो नमः। ह्यः वयं त्रीन् सुभाषितम् इत्यस्य पाठस्य त्रीन् श्लोकान् अपठाम। त्रयः श्लोकाः अवशिष्टाः सन्ति। अद्य वयं चतुर्थं श्लोकं पठिष्यामः। छात्राः, वयं जीवने बहुभिः जनैः सह वसामः। कीदृशैः जनैः सह व्यवहारः कर्तव्यः इति एषः चतुर्थः श्लोकः कथयति। सुभाषितं ईदृशम् अस्ति। सद्भिरेव सहासीत सद्भिः कुर्वीत संगतिं सद्भिर्विवादं मैत्रीं च नासद्भिः किंचिदाचरेत्। सर्वप्रथमं वयं पदविभागं कुर्मः। पदानि सन्ति। सद्भिः एव सह आसीत सद्भिः कुर्वीत संगतिं सद्भिः विवादं मैत्रीं च न असद्भिः किंचिद आचरेत्। अधुना सुभाषितस्य अन्वयं कुर्मः। सद्भिः सह एव आसीत सद्भिः सह संगतिं कुर्वीत सद्भिः सह विवादं मैत्रीं च कुर्वीत असद्भिः सह किंचित न आचरेत्। अस्मिन् सुभाषिते चत्वारि वाक्यानि सन्ति। प्रथमं सद्भिः सह एव आसीत। द्वितीयं सद्भिः संगतिं कुर्वीत। तृतीयं सद्भिः विवादं मैत्रीं च कुर्वीत। चतुर्थं असद्भिः किंचित न आचरेत्। सद्भिः पदस्य तात्पर्यं सज्जनैः उत्तमैः जनैः च। सत् इति पुल्लिंग शब्दस्य तृतीया विभक्तेः बहुवचनं रूपं भवति सद्भिः। एव पदस्य तात्पर्यम् इत्यत्र केवलम्। आसीत पदस्य तात्पर्यं भवति उपविशेत। आस धातुः अत्र धातु वर्तते आस। विधिलिंग लकारस्य प्रथमपुरुषस्य एकवचनं रूपं भवति आसीत। संगतिः पदस्य तात्पर्यं वासः सह गतिः।
संगति इति इकारांत स्त्रीलिंग शब्दस्य द्वितीया विभक्तेः एकवचनं रूपं भवति। कुर्वीत इत्युक्ते कुर्यात् करणीयम्। क्री धातोः विधिलिंग लकारे प्रथम पुरुषस्य एकवचनं रूपं भवति कुर्वीत। आत्मनेपदी रूपं भवति कुर्वीत। विवादः इत्युक्ते चर्चा भवति। चर्चा वादः डिस्कशन। विवाद इति अकारांत पुल्लिंग शब्दस्य द्वितीया विभक्तेः एकवचनं रूपं भवति विवादम्। मैत्रीं मैत्रीं पदस्य तात्पर्यं मित्रताम् सख्यं फ्रेंडशिप। मैत्री इति इकारांत स्त्रीलिंग शब्दस्य द्वितीया विभक्तेः एकवचनं रूपं भवति मैत्रीम्। औषधिभिः अर्थात दुर्जनैः सह। असत् इति तृतीया विभक्तेः पुल्लिंग शब्दस्य तृतीया विभक्तेः बहुवचनं रूपं भवति औषधिभिः। न किंचित् पदस्य तात्पर्यं भवति किमपि न। किमपि न। आचरेत् पदस्य तात्पर्यं भवति व्यवहरेत्। आचरेत् इति आ उपसर्गपूर्वकस्य चर धातोः विधिलिंग लकारे प्रथम पुरुषस्य एकवचनं रूपं भवति आचरेत्। अधुना वयं पश्यामः अवगच्छामः च कैः सह एव आसीत्। उत्तरं भवति सद्भिः सह एव आसीत्। तात्पर्यं भवति सज्जनैः सह एव उपविशेत्। पुनः सद्भिः संगतिं कुर्वीत पदस्य तात्पर्यं भवति सज्जनैः सह मिलित्वा या सम्मिल्य गमनागमनं करणीयम्। सज्जनैः सह एव। पुनः सद्भिः विवादं मैत्रीं च पदस्य वाक्यस्य तात्पर्यं भवति सज्जनैः सह एव चर्चा मित्रता वा करणीया। विवादः पदस्य तात्पर्यम् अत्र चर्चा डिस्कशन भवति। तो सज्जनैः सह एव चर्चा मित्रता वा करणीया। सज्जनैः सह किमर्थं करणीया? तो सज्जनैः सह संभाषणेन वादेन चर्चया च अस्माकं विचारस्य वृद्धिः भवति। यदा वयं चर्चां कुर्मः संभाषणं कुर्मः तदा अस्माकं ये विचाराः सन्ति ते वृद्धिम् आप्नुवन्ति। असद्भिः किंचित न आचरेत्। कैः सह किंचित अपि न आचरेत्। असद्भिः सह किंचित न आचरेत्। अर्थात दुर्जनैः सह किंचित अपि न व्यवहरेत्। ये दुर्जनाः जनाः सन्ति तेषां सह किमपि व्यवहारं न करणीयम्। तात्पर्यं भवति साधुजनैः सज्जनैः सह सर्वदा भवितव्यम्। तेषां वचनं श्रुत्वा कार्यं दृष्ट्वा अस्माकं विकासः भवति।
दुर्जनैः सह वासः कदापि मा भवतु। दुर्जनान् दृष्ट्वा तेषां वचनं श्रुत्वा वयम् अपि अनुकरणं कुर्मः। तेन अस्माकम् अधोगतिः भवति। अतः दुर्जन संगतिः मा करणीयः, मा आचरणीयः। सर्वदा सज्जन संगतिः एव कुर्यात्। सम्प्रति हिंदी भाषायाम् अर्थम पश्यामः। हिंदी में अर्थ देखते हैं कि इस संसार में सज्जनों के साथ ही निवास करना चाहिए या बैठना चाहिए, उनके साथ ही संगति करनी चाहिए। सज्जनों के साथ ही वाद विवाद और मित्रता करनी चाहिए। दुर्जनों के साथ किसी भी प्रकार का व्यवहार नहीं करना चाहिए। अस्तु, अधुना वयं पंचमं सुभाषितं पठामः। श्लोकः ईदृशः वर्तते। धनधान्य प्रयोगेषु विद्यायाः संग्रहेषु च आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। सम्प्रति पद विभागं करोमि। धन धान्य प्रयोगेषु विद्यायाः संग्रहेषु च आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। अन्वयं पश्यामः। धन धान्य प्रयोगेषु विद्यायाः संग्रहेषु च आहारे व्यवहारे च अपि त्यक्तलज्जः सुखी भवेत्। त्यक्तलज्जः इत्यस्य अर्थः यः लज्जां त्यक्तवान्। लज्जा इति पदस्य तात्पर्यं संकोचः। धन धान्य प्रयोगेषु इत्यस्य अर्थः भवति धनस्य धान्यस्य च उपयोगेषु व्यवहारेषु। धन धान्य प्रयोग इति अकारांत पुल्लिंग शब्दस्य सप्तमी विभक्तेः बहुवचनं रूपम् अस्ति। सप्तमी विभक्तेः बहुवचनं रूपं भवति धन धान्य प्रयोगेषु। त्यक्तलज्जः संकोचरहितः। त्यक्तलज्जः इति अकारांत पुल्लिंग शब्दस्य प्रथमा विभक्तेः एकवचनं रूपं भवति त्यक्तलज्जः, यथा बालकः। सुखी इत्यक्तु प्रसन्नः सन्तुष्टः। सुखिन् इति मूल शब्दः अत्र वर्तते। सुखिन् इति पुल्लिंग शब्दस्य प्रथमा विभक्तेः एकवचनं रूपं भवति सुखी। भवेत् इत्यस्य अर्थः वर्तेत्। भूधातोः विधिलिंग लकारे प्रथम पुरुषस्य एकवचनं रूपं भवति भवेत्। विद्यायाः पदस्य तात्पर्यं शिक्षायाः, ज्ञानस्य। विद्या इति आकारांत स्त्रीलिंग शब्दस्य षष्ठी विभक्तेः एकवचनं रूपं भवति विद्यायाः। संग्रहेषु एकत्रीकरणेषु। संग्रह इति अकारांत पुल्लिंग शब्दस्य
सप्तमी विभक्ति है, बहुवचनम रूपम भवति संग्रहेषु। आहारे भोजने, आहार आचरण, आहार मतलब आहार पद से तात्पर्य भवति भोजनम। अकारांत पुल्लिंग शब्दस्य सप्तमी विभक्ति है, एक वचनम रूपम भवति आहारे। व्यवहारे आचरणे, अत्रापि पुल्लिंग शब्दस्य व्यवहार इति पुल्लिंग शब्दस्य सप्तमी विभक्ति है, रूपम भवति व्यवहारे। अधुना वयं श्लोकस्य भावः अर्थं वा पश्यामः। प्रथमः श्लोकः वर्तते, प्रथमः वाक्यांशः वर्तते, कः सुखी भवति? उत्तरं भवति त्यक्तलज्जः सुखी भवति। वयं कदाचित् लज्जाम् अनुभवामः, कदाचित् लज्जा अपेक्षते, किन्तु सर्वदा लज्जा न करणीया। कुत्र कुत्र न करणीया इति श्लोके दत्ता अस्ति। धन प्रयोगे लज्जा न करणीया। धान्यस्य अथवा धान्यपदस्य तात्पर्यम् अन्नं भवति। धान्यस्य तात्पर्यम् अन्नस्य संग्रहे लज्जा अपि न करणीया। विद्या अर्जने अपि लज्जा न भवेत्। भोजन समये च संकोचः न करणीयः। अपि च अन्य दैनिक व्यवहारेषु अपि स्पष्टता निमित्तं, स्पष्टता कारणात् लज्जा त्यक्तव्या। धन धान्य प्रयोगेषु त्यक्तलज्जः सुखी भवेत्। धन धान्य प्रयोगेषु इति शब्दस्य अर्थः अस्ति धनस्य धान्यस्य च उपयोगेषु। वाक्यार्थम् अवगच्छामः। धन प्रयोगे लज्जा न करणीया। धनस्य दाने स्वीकरणे च गणना विषये सर्वदा स्पष्टता आवश्यकी। यथा वयं पश्यामः यत् आपणिकः स्व कार्ये लज्जा न करोति। धान्यस्य अन्नस्य संग्रहे उपयोगे वा लज्जा न करणीया। तत्र संकोच कारणेन हानिः भवितुम् अर्हति, भवितुं शक्नोति। विद्यायाः शिक्षायाः अर्थात पठन समये अस्माकं संशयः भवति। यदि वयं तदा संकोचं विना शिक्षकानाम् अथवा मित्राणां समीपे प्रश्नः न कुर्मः, तदा यदि संकोचं कुर्मः तर्हि किं भवति? ज्ञानं प्राप्तं न शक्नुमः। ज्ञान प्राप्तो हानिः भविष्यति। अतः विद्याभ्यास समये लज्जा त्यक्तव्या एव। आहारे व्यवहारे च त्यक्तलज्जः सुखी भवेत्। भोजन समये यत् आवश्यकं तत् प्रष्टव्यं, यत् न आवश्यकं तत् मास्तु इति संकोचं विना वक्तव्यम्। अन्यथा कष्टं भवति। आहार पदार्थः अपि व्यर्थः भवति। अन्यजनैः सह सामान्य व्यवहारे अपि यः संकोचरहितः भवति सः सुखम् आपनोति। अधुना तात्पर्यम् अवगच्छामः। धनस्य सम्पत्तेः उपयोगेषु, ज्ञानस्य संग्रहे, भोजन संदर्भे, अन्यैः जनैः सह आचरणे च एतेषु स्थानेषु यः संकोचरहितः भवति
लज्जारहितः भवति तस्य जीवनं सुगमं भवति। हिंदी भाषायाम् अर्थः अस्ति धन धान्य के प्रयोग में, धान्य मतलब फसल अनाज, और विद्या के संग्रह में तथा आहार और व्यवहार में, आहार मतलब भोजन, व्यवहार मतलब हमारा जो व्यवहार है, लज्जा को छोड़ने वाला ही सुखी होता है। अस्तु, अधुना वयं षष्ठं सुभाषितं पठामः। क्षमा वशीकृतिर्लोके क्षमया किं न साध्यते, शांति खड्गः करे यस्य किं करिष्यति दुर्जनः। सर्वप्रथमं श्लोकस्य पदविभागं कुर्मः। क्षमा वशीकृतिः लोके क्षमया किं न साध्यते, शांति खड्गः करे यस्य किं करिष्यति दुर्जनः। अधुना श्लोकस्य अन्वयं करोमि। लोके क्षमा वशीकृतिः अस्ति, क्षमया किं न साध्यते, यस्य करे शांति खड्गः अस्ति तस्य दुर्जनः किं करिष्यति। क्षमा पदस्य तात्पर्यं सहनशीलता। क्षमा इति आकारान्त स्त्रीलिंग शब्दः अस्ति। प्रथमा विभक्तेः एकवचनं रूपम् अस्ति क्षमा। वशीकृतिर्लोके इत्यत्र शब्दद्वयम् अस्ति, वशीकृतिः लोके च। वशीकृतिः इत्युक्ते वशीकरणं, किसी को वश में कर लेना। वशीकृति इति स्त्रीलिंग शब्दः अस्ति। प्रथमा विभक्तेः एकवचनम् अस्ति वशीकृतिः। लोके पदस्य तात्पर्यं संसारे, जगति। लोक इति अकारांत पुल्लिंग शब्दस्य सप्तमी विभक्तेः एकवचनं रूपं भवति लोके। अर्थात अस्मिन् जगति क्षमा सर्वान् वशीकरोति इति अर्थः। पुनः साध्यते, साध धातोः लट लकारे प्रथम पुरुषस्य एकवचनं रूपं साध्यते। अस्मिन् संसारे क्षमा एका महती शक्तिः अस्ति। शांति खड्गः, खड्गः पदस्य तात्पर्यं कृपाणः, हथियार। शांति खड्गः, शांति रूपी तलवार। शांति कृपाणः। शांति खड्ग इति अकारांत पुल्लिंग शब्दस्य प्रथमा विभक्तेः एकवचनं रूपम् अस्ति शांति खड्गः। करे हस्ते, कर इति अकारांत पुल्लिंग शब्दस्य सप्तमा विभक्तेः एकवचनं रूपम्। करिष्यति क्री धातोः लृट् लकारे प्रथम पुरुषस्य एकवचनं रूपम् अस्ति करिष्यति। दुर्जनः, दुष्टः जनः। अधुना वयं पश्यामः यत् श्लोके अस्मिन् वाक्यत्रयम् अस्ति। क्षमा वशीकृतिर्लोके क्षमया किं न साध्यते, शांति खड्गः करे यस्य किं करिष्यति दुर्जनः। सुभाषिते क्षमायाः शान्ते च महत्त्वं वर्णितम् अस्ति। क्षमा वशीकृतिर्लोके अर्थात अस्मिन् जगति क्षमा सर्वान् वशीकरोति इत्यर्थः। क्षमया किं न साध्यते तात्पर्यं भवति अस्मिन् संसारे क्षमा एका महती शक्तिः अस्ति। क्षमाम् उपयुज्य
जनानां वशीकरणं शक्यम्। तृतीयं वाक्यमस्ति शान्तिखड्गः करे यस्य किं करिष्यति दुर्जनः। तात्पर्यं भवति शान्तिः एकं तादृशं शस्त्रं भवति यः अतीव प्रभावशाली भवति। यस्य हस्ते शान्तिरूपी खड्गः भवति दुर्जनः तस्य जनस्य कथमपि हानिं कर्तुं न शक्नोति। वयं संस्कृत अर्थं पश्यामः। क्षमा इति गुणेन सर्वेषां जनानां वशीकरणं कर्तुं शक्यते। यथा पूर्वम् अंगुलिमालः इति हन्ता बुद्धस्य पुरतः आगत्य तं भायितवान्, मारयितुमपि प्रयत्नं कृतवान्, तदापि बुद्धः शान्त्या स्थितवान्। बुद्धस्य तादृशेन व्यवहारेण सह हन्ता अपि क्रोधं परित्यज्य शान्तः भूत्वा सज्जनः जातः। अतः क्षमा शान्तिः वा इति एतत् एकं शस्त्रम् अस्ति। तस्याः तुलना खड्गेन सह कृता अस्ति। तस्य खड्गस्य पुरतः कोऽपि क्रुद्धः स्थातुं न शक्नोति। हिंदी भाषायाम् अर्थं पश्यामः। संसार में क्षमा सबसे बड़ा वशीकरण है। उससे क्या नहीं प्राप्त किया जा सकता। जिसके हाथ में शांति रूपी तलवार हो, दुष्ट उसका क्या बिगाड़ सकता है, अर्थात उसका कुछ भी नहीं बिगाड़ सकता। अस्मिन् पाठे वयं पठितवन्तः यत् जलम्, अन्नं, सुभाषितम् इत्येतेषां महत्त्वं वर्तते। सत्यपालनस्य आवश्यकता भवति। कुत्रापि अहंकारः न करणीयः। कैः सह संगः कर्तव्यः अथवा न कर्तव्यः। स्पष्ट व्यवहारस्य आवश्यकता भवति। जीवने क्षमायाः महत्त्वम् अस्ति इति। छात्राः, पाठः सम्पूर्णः जातः। अधुना अग्रिमायां कक्षायाम् अग्रिमे दिने वयम् अभ्यासस्य हलं कुर्मः। धन्यवादः।